ॐ नमो भगवते वासुदेवाय। चतुर्थः स्कन्दः अथ विंशतितमोऽध्यायः। मैत्रेय उवाच भगवानपि वैकुण्ठः सागं मगवदा विभुः यज्ञैर्यज्ञः परितुष्टो यज्ञभुक्तमभाषद। श्रीभगवानुवाच एष ते काशीद्भङ्गं हयमेधशतस्य क्षमापाय तदात्मानं मुह्य क्षन्तुमर्हसि। सुधिय साधवो लोके नरदेव नरोत्तमाः नाभिद्रुह्यन्ति भूतेभ्यो यर्हि नात्मा कळेबरं पुरुषा यदि मुह्यन्ति त्वादृशा देवमायया श्रम एव परं जातो दीर्घया वृद्धसेवया अदकायमिमं विद्वान् विद्याकामकर्मभिः आरब्ध इति नैवास्मिन् प्रतिबुद्धोऽनुषज्जते असंसक्तशरीरेऽस्मिन् अनुमोल्पादिदे गृहे अपत्ये द्रविणे वापि कः कुर्यान्ममदाम्बुदः एकशुद्धः स्वयं ज्योतिर्निर्गुणोऽसौ गुणाश्रयः सर्वगुणावृतः साक्षी निरात्मात्मानमत्मनपरः यम् एवं सन्दमात्मानम् आत्मस्थं वेद पुरुषः नाज्यते प्रकृतिस्थोऽपि तद्गुणैः समयि स्थितः यस्वधर्मेण मां नित्यं निराशी श्रद्धयान्वितः भजते शनकैस्तस्य मनोराजन् प्रसीदति परित्यक्तगुणः सम्यग् दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्म कैवल्यमश्नुते उदासीनमिवाध्यक्षं द्रव्यज्ञाननक्रियात्मानं कूटस्थमिममात्मानं यो वेदाप्नोति शोभनं भिन्नस्य लिङ्गस्य गुणप्रवाहो दिव्यक्रियाकारकचेतनात्मनः दुष्टासु सम्पत्सु विपत्सु सूरयो न विक्रियन्ते मयि बद्धसौहृदाः समसमानोत्तममध्यमादमः सुखे च दुःखे च जितेन्द्रियाशयः मयोपक्लुता किल शोकसंयुतो विद्वत्सवीरा किल लोकरक्षणम् श्रेय प्रजापालनमेव राज्ञो यत्साम्बराये सुकृतात् षट्मशमम् हर्तान्यदा हृद पुण्य प्रजानाम् अरक्षिता करहरोखमत्ति एवं द्विजाग्राण्युमतानुवृत्त धर्मप्रदानोऽन्यतमो वितास्याका ह्रस्वेन कालेन गृहोपयातान् दृष्टासि सिद्धान् अनुरक्तलोककान् वरं च मत्कञ्जनमानवेन्द्र वृषीषदेकं गुणशीलयन्त्रितः नाहं मखैर्वै सुलभस्तपोभिः ओगेन वा यस्मच्चित्तवर्ती मैत्रेय उवाच स इत्थं लोक गुणा विश्वक्सेनेन विश्वजित् अनुशासित आदेशं शिरसा जगृहे हरेः स्पृशन्तं पादयो प्रेम्णा व्रीडितं स्वेन कर्मणां शतक्रतुं परिज्वश्य विद्वेषं विससर्जः भगवानद विश्वात्मा पृथुनोपहृतार्हणः समुज्जिहानया भक्त्या गृहीतचरणाम्बुजः प्रस्थानाभिमुख्योऽप्येन अनुग्रह विलम्बितः पश्यन् पद्मपलाग्राक्षो न प्रतस्थे सुहृतः सदां स आदिराजा रचिताञ्जलि हरिं विलोकितुं नाशददृशलोचनः न किञ्चनो वाजस बाष्प विप्लवो हृद्योपगुह्या ममदावदस्तिदः अदावमृज्या श्रुकलो विलोकय ननृत्तदुर्गोचरमाहुपुरुषं पदा स्पृशन्दं शिदिमं स उन्नते विन्यस्तहस्ताग्रमुरङ्गविद्विषाः पृथुरुवाजां वरान् विभो त्वद्वरदेश्वराद्भुतः कथं वृणीन गुणविक्रियात्मनां ये नारगाणामभिसन्धि देहिनां तानीश कैवल्यपदे वृणेन च न कामनेनादत्तबह्यदं क्वचिन् न चत्र युष्मचरणाम्बुजासवः महत्तमान्तर्हृदयान् मुगचुन्त्यो विध्वस्वकर्णायुधमेष मे वरका स उत्तमश्लोकमहन्मुगच्योद भवत्पदाम्भोजसुधा कणानिलः
स्मृतिं पुनर्विस्मृतत्वविर्तमानं कुयोगिनां नो वितरत्ययं वरैः यशः शिवं शुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सुकृत् कथं गुणज्ञो विरमेद्विना पशुं श्रीर्यत्प्रवव्रे गुणसङ्ग्रहे श्रयाम् अधा भजे त्वाखिल पुरुषोत्तमं गुणालयं पद्मकरे बलालसः अप्यावयोरेकपदि स्पृदो कलि न स्यात् कृतत्वच्चरणैकदानयोः जगज्जनन्यां जगदीश वैशसं स्यादेव यल्कर्मणि न समीहितं करोषि फल्ग्वप्युरुदीनवत्सलः स्व एव धिष्ण्ये भीरतस्य किं तया भजन्त्य दत्त्वा मद एव साधवो व्युद्धस्मया या गुणविभ्रमोदयं भवत्पदानुस्मरणादृदे सदा निमित्तमन्यद् भगवन्न विद्महे मन्ये गिरं ते जगदां विमोहिनीं वरं वृणीष्वेदि भजन्तमाथयद् वाजानुतन्द्य यदि ते जनासितः कथं पुनः कर्म करोति मोहितः त्वन्माययादा जन ईश्वर वन्दितो यदन्यदा शाशासहृदात्मनो बुधः यदा चरेत् बालकिदं पिता स्वयं तदा त्वमेवार्हसि समीहितुं मैत्रेय उवाच इत्यादिराजेन नुदं स विश्वदृक् तमाकराजन्मयि भक्तिरस्तु ते दृष्ट्ये ते कृता यया माया मदीयां तरति स्म दुस्त्यजां तत्त्वं कुरु मया भीष्टम् अप्रमत्त प्रजापते मदादेशकरो लोकः सर्वत्राप्नोति शोभनं मैत्रेय उवाच इति वैन्यस्य राजर्षः प्रतिनन्द्यार्थवध्वजः पूजितोऽनुगृहीत्वैनं गन्तुं चक्रेक्षुदो मदिं देवर्षि पितृगन्धर्व सिद्धचारणपन्नगाः किन्नराप्सरसो मर्त्याः खगाभूतान्यनेकशकां यज्ञेश्वर धिया राज्ञा वाग्वित्ताञ्जलिभक्तिदिहा सवाञ्छिता ययु सर्वे वैकुण्ठानुगतास्तदकां भगवानभिराजर्षे सोपाध्यायस्य चाच्युतः हरन्निव मनोमुष्य स्वधाम प्रत्यपद्यतः अदृष्टाय नमस्कृत्य नृपसन्दर्शितात्मने अव्यक्ताय च देवानां देवाय स्वपुरं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।